सुमन्यु यस्य ज्ञानदया सिन्धोरगाधस्यानघावनः सेव्यतामक्षयो धीरः स श्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः। अस्माभिः गते पाठे यद्यत् पठितं तत् सकृत्स्मरामः। आ, तत्र गते पाठे वयम् एकं पद्यं पठितवन्तः, किञ्च अष्टषष्टितमः पाठः गतपाठः प्रवृत्तः। तत्र कुबेरनामसु एव किन्नरेशो वैश्रवणः पौलस्त्यो नरवाहनः यक्षैकपिङ्गैडविड शीतपुण्यजनेश्वराः इति पठितम्। इदानीम् अस्माभिः केचन अन्येपि विषयाः अग्रिमेण पद्येन पठनीयाः सन्ति। यथा कुबेरस्य उद्यानस्य एकं नाम, कुबेरपुत्रस्य एकं नाम, कुबेरस्थानस्य एकं नाम, कुबेरपुर्याः एकं नाम, कुबेरविमानस्य च एकं नाम इति एकस्मिन् पद्ये कुबेरविषये सङ्कलनं ग्रन्थकर्त्रा कृतमस्ति। पद्यमेवं भवति। अस्योद्यानं चैत्ररथं पुत्रस्तु नलकूवरः कैलासस्थानम् कैलासस्थानमलकापूः विमानं तु पुष्कलम्। पुष्क पुष्कलम् इति खलु? नैव, पुष्पकम्। पुष्पकं सम्यगेव लिखितमस्ति। विमानं तु पुष्पकम्। अस्तु। एवञ्च नवषष्टितमस्य पाठस्य आरम्भः अपि भवति। तर्हि अत्र पश्येम एकक्षणम्। अस्योद्यानं तत्र चैत्ररथम् इत्युक्तम्। तर्हि तत्र आदौ उद्यानम् इत्येतस्य व्युत्पत्तिमपि कथयति। यद्यपि उद्यानस्य एकं नाम अस्ति चैत्ररथं मुख्यं यदस्ति, परन्तु उद्यानशब्दस्य अपि व्युत्पत्तिं कथयति। किं कथयति? उद्यान्ति अस्मिन्, पूर्वकः या प्रापणे इति धातुः अत्र वर्तते। तर्हि तत्र ल्युट् सम्यक् प्रत्ययः भवति अधिकरणार्थे। उद्यान्ति अस्मिन् इत्युक्तं खलु। तर्हि उद् या युस्थाने अनादेश उद्यान इति सिद्धं भवति तावदेव। तस्य नाम अस्ति चैत्ररथं। तस्य व्युत्पत्तिं कथयति। कश्चन अस्ति चित्ररथः निर्माता, तेन निर्वृत्तं नाम तेन निर्मितम् इत्यर्थे चित्ररथशब्दात् तेन निर्वृत्तम् इत्यनेन अणप्रत्ययः भवति। आदिवृद्धिः अलोपादिकं कृत्वा चैत्ररथ इति शब्दः सिद्धः तद्धितान्तः भवति। ततः विभक्तिकार्ये कृते चैत्ररथम् इति रूपमपि तत्र सिद्धं भवति इति अस्ति। इति महोदय व्याख्यानं न दृश्यते। तथा वा? आं महोदय। सर्वैः न दृश्यते? वंशीजी, विजयाजी? दृश्यते खलु। नवषष्टितमः पाठः इति भवता न न न न न, व्याख्यानं पुस्तकं दृश्यते न वा? न पुस्तकं न दृश्यते। एकक्षणम्, अहं पुनः शेर् करोमि। अधुना दृश्यते? इदानीं दृश्यते। सम्यक्।
बहु न पठितम् अस्माभिः एतदेव अस्ति उद्यान्ते अस्मिन् इति उदुपसर्गपूर्वकात् या धातोः ल्युट् उद्यानं तदनन्तरं चित्ररथेन निर्वृत्तम् अणिसति चैत्ररथम् इति रूपं सिद्धं भवति एकं कुबेराक्रीडस्य आक्रीडम् इति उद्यानस्य नामान्तरं भवति आक्रीडम् इत्यपि वदन्ति समीचीनम् इदानीं कुबेरपुत्रस्य एकं नाम अस्ति तत्र कथयन्ति पुत्रस्तु नलकूबरः इति कथयति नाम यः पुत्रः अस्ति सः नलकूवरः तस्य नाम नलकूवरः अस्ति तर्हि तत्र कथयति नलः कूवरः युगन्धरः इति कथयति यस्य बहुव्रीहिः अस्ति हम्म। तर्हि प्रकृते युगन्धरः इत्येतस्य अर्थाः नाम कूवरशब्दस्य एव पर्यायशब्दः वर्तते युगन्धर इति शब्दः तर्हि युगन्धर इति किं भवति इति चेत् तत्र शब्दकल्पतरुमे लिख्यते यत्र रथस्य युगकाष्ठम् आसज्यते रथस्य कर्षणाय एकं काष्ठं भवति तस्य नाम भवति युगम् कालवाचकः युगशब्दः भिन्नः एषः आसज्यते नाम स्थाप्यते संयोज्यते वा तत्र रथस्याश्वाः यत्र बध्यन्ते बध्यन्ते तद्युगकाष्ठं तद्युगं धरति इति युगन्धरः नाम वस्तुतः युगन्धरः कश्चन वृषभः अपि भवितुमर्हति अश्वः अपि भवितुमर्हति अथवा कालाख्यं युगं धरति सः अपि युगन्धरः भवितुमर्हति अत्र कूवरशब्दस्य पर्यायशब्दः अस्ति तत्र युगन्धरः इति किञ्च कूवरशब्दः तदेव तस्यापि व्युत्पत्तिः अस्ति कुशब्दात् वरच प्रत्ययः भवति तत्सर्वं यथाक्रमम् अग्रे आगच्छेत् तदा ज्ञास्यते कुब्जकः इत्यपि तस्य अर्थः एवम् अर्थाः तत्र उक्ताः सन्ति अग्रे किं कथयति त्रिकाण्डशेषे तु पुत्रौ तु नलकूवरौ इत्युक्तम् तथा चेत् तर्हि द्वौ पुत्रौ स्यातामस्य नलः एकः कूवरः अपरः इति त्रिकाण्डशेषकोशे तथा लिखितमस्ति तत्तु नासत्यौ इति वेदौपचारिकं बोध्यम् नाम वेदसम्बद्धं तत् किमपि अस्ति नलकूवरमणिग्रीवयोः तत्पुत्रयोः पुराणप्रसिद्धत्वात् नाम कुबेरस्य वस्तुतः द्वौ पुत्रौ स्तः नलकूवरः एकः मणिग्रीवः अपरः नलगूवरमणिग्रीवौ इति ख्यातौ श्रियान्वितौ इति भागवतं भागवते एवं रीत्या कुबेरस्य पुत्रद्वयस्य तत्र अ, विवरणं लभ्यते नाम अन्यविधम् अत्र प्रमाणं स्थापितवान् अस्ति परन्तु अमरकोशकारेणापि नलः पृथक् कूवरः पृथक् इति न परिगणितं वर्तते तत्र नलकूवरः इति एकः पुत्रः अपरः पुत्रः तु मणिग्रीवः इति अन्यत्र लभ्यते एतेन तु एकः एव पुत्रः परिगणितः वर्तते पुत्रौ तु नलकूवरौ इति यदस्ति तत्र तु किञ्चित् वेदौपचारिकम् इति उक्तं तर्हि वेदे तस्य भिन्नार्थत्वेन स्वीकारः अस्ति वा नासत्यौ इत्यादिषु इत्यादिमन्त्रेषु तद्द्रष्टव्यं सः अनुसन्धानस्य विषयः भवितुम् अर्हति तत्र वेदे कस्मिन् प्रसङ्गे किमर्थं तत्र पृथक् कथनम् अस्ति सम्यक् नाम ग्रन्थकारस्य अभिप्रायेण तु नलकूवरः इति एकः एव पुत्रः इति महोदय क्षम्यताम् अत्र नलः कूवरो यस्य इति बहुव्रीहि समासः नलः को अर्थः नलः इति नलस्य शब्दस्य वस्तु बहवः अर्थाः सन्ति इदानीं यथा अमरकोशे एव तत्र तृणविशेषः इत्यपि अस्ति धमनः पोटकलः नालः नाली जिसे हम कहते हैं प्लास्टिक की लोहे की कुछ नडः कुधिरन्ध्रः कीचकः दीर्घवंशः शून्यमध्यः विभीषणः छिद्रान्तः मृदुपत्रः वंशपत्रः बहवः अर्थाः सन्ति
अतः कः अर्थः ग्राह्यः अत्र तत्तु द्रष्टव्यं महोदय। तदर्थम् इतोपि इतिहासः ज्ञातव्यः स्यात्। यत् नलशब्दस्य अत्र कः सम्बन्धः तावदेव। अथ नलः कूवरः अस्ति यस्य, तर्हि कूवरशब्दस्य यः अर्थः अस्ति सः तत्समः अथवा तदर्थे प्रयुक्तः नरशब्दः भवितुमर्हति इति द्रष्टव्यम्। नलाकारः कश्चन युगन्धरः तस्य अस्ति वा, यस्य जिसका आकार नाली की तरह एक होता है, वो जिसका युगंधर है, तादृशी विवक्षा वा इति। इतोपि अत्र नामकरणे इतिहासः एव प्रमाणम्, इतिहासज्ञाश्च प्रमाणम्। सम्यक्। अग्रे कथयति कैलासः स्थानम्, नाम कुबेरस्थानस्य एकं नाम अस्ति। किं? कैलासः। क शब्दः जलार्थवाचकः भवति। अतः के नाम जले, लासः नाम लसनम् अस्य। अ, अत्र व्यधिकरणबहुव्रीहिः वर्तते सत्ये। पूर्वपदं सप्तम्यन्तं सप्तमी विशेषणे बहुव्रीहौ इत्यनेन के इत्यस्य पूर्वनिपातः। तर्हि के अर्थात् जले लासः वर्तते यस्य, सः केलासः। कः सः? स्फटिकः इति अत्र उच्यमानम् अस्ति। हम्म। हलदन्तात् इत्यलुक्, नाम के इति सप्तम्याः अलुक् जातः अस्ति। हलदन्तात् सप्तम्याः संज्ञायाम् इति सूत्रेण तस्यायं कैलासः, तस्य अयम् इत्यर्थे कैलासः इति सिद्ध्यति। यद्वा केलीनां समूहः कैलम्। हा, तस्य न तर्हि केलासशब्दः साधितः खलु। तस्य तस्येदम् इत्यनेन अण भविष्यति, ततः कैलास आदिवृद्धिः भविष्यति, कैलासः इति विशेषण तद्धितान्तं विशेषणपदम् अस्य पर्यायवाचकत्वेन सिद्धं भविष्यति। कस्य? कुबेरस्य। अपरमपि प्रकारं कथयति, यद्वा केलीनां समूहः कैलम्। हम्म। केली शब्दः क्रीडार्थेऽपि अस्ति मान्यः, अन्येपि अर्थाः भवितुमर्हन्ति। कोशाः तत्र प्रमाणं द्रष्टव्यः। परिहासः, द्रवः, लीला, क्रीडा इत्यादिषु अर्थेषु। तर्हि तस्य समूहः कैलम् अस्ति। न हा, केलीनां समूहः कैलम् अस्ति, तस्य समूहः इत्यनेन केलिशब्दात् अणिसति कैलमिति सद्यति। तेन आस्यते अत्र, नाम कैलेन यत्र आस्यते। तर्हि कैल इति करणोपपदे सति, तृतीयान्ते उपपदे सति आसधातोः हलश्च इत्यनेन घञ् प्रत्ययः भवति। कै लस् घञ्। हाँ हाँ, कै कैल आस घञ्, घञः अवशिष्यते। दीर्घसन्धि कैलास अकैलास, एवमपि तत्र रूपसिद्धिः उक्ता वर्तते। द्विधा रूपसिद्धिः अत्र उक्ता वर्तते इति अस्ति विषयः। सम्यक्। अग्रिमं कथयति, तस्य पुर्याः नाम अस्ति पूः नगरी। कुबेरपुर्याः एकं नाम अस्ति। किं नाम अस्ति? अलका। हम्म। अलका पूः। अलति भूषयति। अलभूषणादिषु इति धातुः अस्ति। अलधातोः कुन् शिल्पिसंज्ञोरपूर्वस्यापि इति उणादिसूत्रेण कुन् प्रत्ययः भवति। कुनः वु अवशिष्यते। तस्य स्थाने युवोरनाको इत्यनेन अनादे स्थाने कून् महोदय, कून्। कुन् अस्ति खलु, अस्य वु अवशिष्यते खलु। आम् आम्। युवोरनाको, हा, अकादेशः भवति सत्यम्। ककारस्य इति संज्ञा, नकारस्य इति संज्ञा, वु अवशिष्यते, तस्य स्थाने अकादेशः। अतः अल् अका, अलका। पुनः टाप्, अलक आ। अलक आ इति स्थिते प्रत्ययस्थातकातपूर्वस्यादिदाप्यसुख इत्यनेन सूत्रेण लकारोत्तरवर्तिनः अकारस्य इकारादेशः प्राप्तः भवति। परन्तु क्षेपकादित्वान्न इति किमपि निषेधः तत्र अस्ति। एतेन इत्थं न भवति। अतः लकारोत्तरवर्ति अकारः यथा अस्ति तथैव तिष्ठति। इत्थस्य निषेधः भवति, अन्यथा अलिका इति भवति स्म। अतः अलका इत्येव भवति इति भावः। अलका कुबेरपुर्याम् अस्त्रियां चूर्णकुन्तले इति मेदिनीकोशे
अपि तत्र उक्तं वर्तते कुबेरपुर्यां तत्र अस्ति स्त्रीलिङ्गे अस्त्रियां चूर्णकुन्तले चूर्णकुन्तलार्थे स्त्रीलिङ्गे न भवति तत्र अलकं किमपि एवं स्यात् चूर्णकुन्तलम् इति किं तदर्थं कोशान्तराणि द्रष्टव्यानि एकं कुबेरपुर्याः नाम एवम् अस्ति सम्यक् येन तस्य विमानं किम् अस्ति तत् पश्यामः विमानं तु पुष्पकम् इति अस्ति पुष्प्यति इति अस्ति दैवादिकः धातुः प्रायः षण्विकरण पुष्पविकसने इति धातुः सत्यं दैवादिक कुन् प्रत्ययः अत्र पूर्वं कुन् शिल्पीसंज्ञयोः इति पठितं खलु तेनैव कुन् प्रत्ययः तस्य अकादेशः पुष्प अक पुष्पक विभक्तिकारे कृते पुष्पकम् इति सिद्ध्यति पुष्पम् इव वा नाम पुष्पाकृतिः तस्य वर्तते तद्वत् सः तद्विमानं दृश्यते अतः अस्मिन् अर्थे इवे प्रतिगतो इत्यनेन सूत्रेण कन् प्रत्ययः भवति पुष्प कन् कनः क अवशिष्यते पुष्पक ततः विभक्तिकार्ये कृते पुष्पकम् इति सिद्ध्यति हम्म। अत्र अग्रे किमपि अत्र न उच्यते मेदिनीकोशस्य काश्चन पङ्क्तयः सन्ति ताः अवगन्तुं प्रयत्नं कुर्मः किं वदति विमानं तु पुष्पको अस्ति नाम नपुंसकलिङ्गे विमानमस्ति नगरी त्वल्का प्रभा नाम तस्य नगरी तु अल्का अस्ति अलका अस्ति प्रभा इत्यपि तस्य नामान्तरं स्यात् इति शब्दार्णवात् शब्दार्णव कोशकारणात् पुंस्त्वमपि तर्हि विमानं तु पुष्पकोऽस्ति अच्छा अच्छा पुष्पकः पुल्लिङ्गे प्रयुक्तमस्ति नाम शब्दार्णवकोशस्य पुल्लिङ्गे अपि व्यवहारः अस्ति अतः पुल्लिङ्गे अपि भवितुमर्हति इति ततः कथयति एतत्तु शब्दार्णवविषयः एषः ततः मेदिनीकोश पङ्क्तिः अपि उद्धरति किमस्ति एकक्षणं। पुष्पकं रीतिपुष्पे च विमाने धनदस्य च पुष्पकशब्दः रीतिपुष्पे अस्ति रीतिपुष्पं किं द्रष्टव्यं विमाने धनदस्य च विमानार्थे धनदस्य विमानं धनदः कः कुबेरः तस्य विमानार्थे एतदस्ति नेत्ररोगे नेत्ररोगार्थे अस्ति तथा रत्नकङ्कणे रत्नकङ्कणे रत्नस्य कङ्कणं यद् भवति निर्मितं तदर्थे अपि पुष्पकम् अस्ति च रसाञ्जने रसाञ्जनार्थे अपि अस्ति पुनः लौहकांस्ये लौहस्य अर्थे कांस्यार्थे च हम्म। मृदङ्गारशकट्यां हम्म। मृदङ्गारार्थे शकट्यार्थे च नपुंसकत्वं भवति एवं भिन्नभिन्नार्थेषु भिन्नभिन्नलिङ्गनिर्देशः कोशान्तरेऽपि दृश्यते तत्सर्वमपि यथा यथामत्र ज्ञातव्यम् इति अस्ति विषयः सम्यक् मान्यः तर्हि एते विषयाः अस्माभिः अद्य पठिताः अद्यतनपाठमादाय प्रश्नः आं महोदय महोदय अस्मिन् विमानम् इति विषये अत्र एकः पङ्क्तिः अस्ति विमानं तु पुष्पक अस्त्री नगरी तु अलका प्रभा इत्युक्ते को अर्थः महोदय पुष्पक अस्त्री इत्युक्ते पुल्लिङ्गे अपि च नपुंसकलिङ्गे हाँ यस्य लिङ्गद्वयम् लिङ्गस्य निषेधः कृतः तर्हि अवशिष्टलिङ्गं तस्य भवति पुष्पकः पुल्लिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति। अस्तु महोदय अग्रे नगरी तु अलका प्रभा इति को अर्थः तद् श्लोकस्य भिन्नांशः वर्तते नाम तस्य कुबेरस्य नगरी अलका इत्युच्यते अपि च प्रभा इत्यपि नामद्वयं तस्य नगर्याः अस्ति समग्रमेव श्लोकमत्र दत्तवान् सः तावत् अलका प्रभा इत्यस्य विमानेन सह सम्बन्धः नास्ति इति चिन्तयामि तो किन्तु ते अपि पुल्लिङ्गे अस्ति न न न न न। अस्त्री इति सम्बन्धः तु विमानम् इत्यनेन सह एव अन्वयः नगरी अस्तु विषयेन एवं अस्तु अस्तु तथा अस्ति। महोदय उपरि अपि एकः तत्र कैलास इति विषये आम् आम् अत्र महोदय एवं लिखितं
कैलासस्फटिकः। हाँ, तस्य पर्याय शब्द। तस्मात् पूर्वं लिखितं महोदय, जले लासलसनम् अस्य। हम्म। लासलसनम् अस्य इति को अर्थः? हाँ, लस विलास है, जल में विलास है जिसका, मतलब विराजमानता है, विद्यमानता है जिसकी। जो आप अस्तु। बी उपसर्ग पुरुष से विलास समझते हैं, तदेव भवान तद विनापि अवगच्छतु तावदेव। लासः लसनं नाम विलसनम्। अस्तु, पुनः महोदय, अत्र केलीनां समूह। हाँ, केली इत्युक्ते को अर्थः महोदय? तदेव केली। केचन अर्थः उक्तः खलु मया, क्रीडा, आम्। अन्यविध क्रीडा तेषु परिहास। यथा यथं, हाँ, यथा युक्तम् अर्थः ग्राह्यः तेषां समूहः कैलम्। ततः तेन कैलेन आस्यते इति कैलासः। कैलेन आस्यते यत्र सः कैलासः, एवं तत्र। महोदय, अयम् अयं कैलास पर्वत इति, यत्र शिव अपि तदेव अस्ति। स्यात्, स एव स्यात्, तदेव तस्यापि स्थानं स्यात्। अस्तु हम्म। महोदय, प्रथमम् अस्ति महोदय उद्यानं। तत्र महोदय ल्युट् इति प्रत्यय करणे भावे अर्थम्। हाँ, अस्मिन् अधिकरणमुक्तं खलु। अधिकरणम्। हाँ, व्युत्पत्त्या एव अस्मिन्। ज्ञायते। आम् आम् आम्। सम्यक्, धन्यवादः महोदय। तर्हि सम्यक्। अन्यः कोऽपि प्रश्नः तर्हि प्रष्टुं शक्यते, अन्यथा मङ्गलं कुरु। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणा सेव्यतामक्षयो धीरा सश्रियेषामृताय च। एवञ्च नवषष्टितमः पाठः अस्माकं क्रमे स्वर्गवर्गस्य प्रथमकाण्डस्य सम्पन्नः। अग्रिमे पाठे अग्रिमान् शब्दान् इतोपि पठिष्यामः। भवन्तः सार्धषड्वादनात् उपस्थिताः, तदर्थं धन्यवादाः। इतोपि अग्रे कञ्चित् कालम् एषा कक्षा सार्धषड्वादने एव करणीया अस्ति इति अस्ति। पश्यामः यथा सूचना, नाम यदि परिवर्तनं स्यात् तर्हि सूचयिष्यामः। सद्यः सार्धषड्वादनात् यथा यथोपलब्धिः भवन्तः आयान्तु। सर्वेषां शुभदिनं, नमो नमः। धन्यवादः महोदय। धन्यवादः।